श्री अपराजिता स्तोत्रम् विनियोगः। ॐ अस्या वैष्णव्याः पराया अजिताया महाविद्यायाः वामदेव बृहस्पति मार्कण्डेया ऋषयः गायत्र्यौष्लिग्नष्टुबृहते छन्दांसि लक्ष्मीनृसिंहो देवता। ॐ क्लीं श्रीं ह्रीं बीजं हुं शक्तिः सकलकामनासिद्ध्यर्थम् अपराजितविद्यामन्त्रपाठे विनियोगः। ॐ नीलोत्पलदलश्यामां भुजङ्गाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवी वैष्णवीमपराजितां बालेन्दुशेखरां देवीं वरदाभयदायिनीं नमस्कृत्य पपाठैनां मार्कण्डेयो महातपाः। मार्कण्डेय उवाच। शृणुष्व मुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधनीं देवीं वैष्णवीमपराजिताम्। ॐ नमो नारायणाय नमो भगवते वासुदेवाय नमोऽस्त्वनन्ताय सहस्रशीर्षाय क्षीरोदार्णवशायिने शेषभोगप्रियङ्काय गरुडवाहनाय अमोघाय अजाय अजिताय पीतवाससे। ॐ वासुदेव संकर्षण प्रद्युम्न अनिरुद्ध हयग्रीव मत्स्य कूर्म वाराह नृसिंह अच्युत वामन त्रिविक्रम श्रीधर राम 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 वरद वरद वरदो भव। नमोऽस्तु ते स्वाहा। ॐ असुर दैत्य यक्ष राक्षस भूत प्रेत पिशाच कूष्मांड सिद्ध योगिनी डाकिनी शाकिनी स्कंदग्रहान् उपग्रहान् नक्षत्रग्रहाश्चान्या हन हन पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चूर्णय चूर्णय शङ्खेन चक्रेण वज्रेण शूलेन गदया मुसलेन हलेन भस्मीकुरु कुरु स्वाहा। ॐ सहस्रबाहो सहस्रप्रहरणायुध जय जय विजय विजय अजित अमित अपराजित अप्रतिहत सहस्रनेत्र ज्वल ज्वल प्रज्वल प्रज्वल विश्वरूप बहुरूप मधुसूदन महावराह महापुरुष वैकुंठ नारायण पद्मनाभ गोविंद दामोदर हृषीकेश केशव सर्वासुरोत्सादन सर्वभूतवशंकर सर्वदुःस्वप्नप्रभेदन सर्वयन्त्रप्रभञ्जन सर्वनागविमर्दन सर्वदेव महेश्वर सर्वबन्धविमोक्षण सर्वाहितप्रमर्दन सर्वज्वरप्रणाशन सर्वग्रहनिवारण सर्वपापप्रशमन जनार्दन नमोऽस्तु ते स्वाहा। विष्णोर्यमनुप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धिर्विष्णोः परमवल्लभा। नानया सदृशं किञ्चित् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि ह्यभयामपराजितां या शक्तिर्मामके वत्स रजोगुणमयी मता सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता सर्वकामदुधावत्स। शृणुष्वैतां ब्रवीमि ते। य इमामपराजितां परमवैष्णवीमप्रतिहतां पठति सिद्धां स्मरति सिद्धां महाविद्यां जपति पठति शृणोति स्मरति धारयति कीर्तयति वा न तस्याग्निवायुवज्रो पलाशनिवर्षभयं न समुद्रभयं न ग्रहभयं न चौरभयं न शत्रुभयं न शापभयं वा भवेत्। क्वचिद्रात्र्यन्धकारस्त्रिराजकुलविद्वेषे विषगरगरद वशीकरण विद्वेषणोच्चाटनवध बन्धनभयं वा न भवेत्। एतैर्मन्त्रैरुदाहृतैः सिद्धैः संसिद्धपूजितैः ॐ नमोऽस्तु ते अभये अनघे अजिते अमिते अमृते अपरे अपराजिते पठति सिद्धे जपति सिद्धे स्मरति सिद्धे एकोनाशीतितमे एकाकिनी निश्चेतसे सुद्रुमे सुगन्धे एकान्नशे उमे ध्रुवे अरुन्धते गायत्रे सावित्रे जातवेदसे मानस्तोके सरस्वते धरणी धारणी सौदामनी अदिति दिति विनते गौरी गान्धारे मातंगे कृष्णे यशोदे सत्यवादिनी ब्रह्मवादिनी काली कपालिनी करालनेत्र भद्रे निद्रे सत्योपयाचनकरे स्थलगतं जलगतं अन्तरिक्षगतं वामां रक्ष सर्वोपद्रवेभ्यः स्वाहा। यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकबन्ध्या च या भवेत्। धारयेद्या इमां विद्या मेतैर्दोषैर्न लिप्यते। गर्भिणी जीववत्सा स्यात् पुत्रिणी स्यान्न संशयः। भूर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दनैः एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत्। रणे राजकुले द्यूते नित्यं तस्य जयो भवेत्। शस्त्रं वारयते ह्योषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां क्षिप्रं नाश्यति च व्यथां शिरोरोगज्वराणां न नाशिनी सर्वदेहिनाम्। इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिमात्रेण भयं क्वापि न जायते। नोपसर्गा न रोगाश्च न योधा नापि तस्कराः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः। यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः अग्निर्भयं न वाताच्च न समुद्रान्न वै विषात्। कार्मणं वा शत्रुकृतं वशीकरणमेव च उच्चाटनं विस्तम्भनं च विद्वेषणमथापि वा न किञ्चित् प्रभवेत् तत्र यत्रैषा वर्तते भया। पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान्। हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्याम्बरधरां पद्मरागसप्रभां पाशाङ्कुशाभयवरैरलङ्कृतसुविग्रहां साधकेभ्यः प्रयच्छनतीं मन्त्रवर्णामृतान्यपि। नातः परतरं किञ्चिद् वशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा। प्रातः कुमारिकाः पूज्याः खाद्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रीत्या प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं दारिद्र्यदुःखशमनीं दौर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वरक्षसां डाकिनी शाकिनी स्कन्ध कूष्माण्डानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपतेः। तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकहन्निकं द्वयह्निकं च चातुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं तथा चातुर्मासिकं पाञ्चमासिकं षाड्मासिकं वातिकपैतिकज्वरं श्लैष्मिकं सान्निपातिकं तथैव सततज्वरं मौहूर्तिकं पैत्तिकं शीतज्वरं विषमज्वरं द्वयह्निकं त्र्यह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयते नित्यं स्मरणादपराजिता। ॐ ह्रीं हन हन काली शर शर गौरी धम धम विद्ये आले ताले माले गंधे बंधे पच पच विद्ये नाशय नाशय पापं हर हर संहारय वा दुःस्वप्न विनाशिनी कमलस्थिते विनायकमातः रजनी संध्ये दुन्दुभिनादे मानसवेगे शङ्खिनी चक्रणी गदिनी वज्रिणी शूलिनी अपसमृत्युविनाशिनी विश्वेश्वरे द्रवणी द्राविणी द्रविणी द्राविणी केशवदयिते पशुपतिसहिते दुन्दुभिदमनि दुर्मद्दमनि शबरिकिरातिमातङ्गे। ॐ द्रं द्रं ज्रं ज्रं क्रं क्रं तुरुत्तुरु ॐ द्रं कुरुक्कुरु। ये मां द्विषन्ति प्रत्यक्षं परोक्षं परोक्षं वा तान् सर्वान् दमदम मर्दय मर्दय तापय तापय गोपय पातय पातय शोषय शोषय उत्साद उत्साद वा ब्रह्माणि वैष्णवी माहेश्वरी कौमारी वाराही नारसिंहे ऐन्द्रि चामुण्डे महालक्ष्मी वैनायिके औपेन्द्रि आग्नेयी चण्डी नैर्ऋते वायव्ये सौम्ये ऐशानी ऊर्ध्वमधो रक्ष प्रचण्डविद्ये इन्द्रोपेन्द्र भगिनी। ॐ नमो देवी जये विजये शान्ति स्वस्ति तुष्टि पुष्टि विवर्धिनी कामाङ्कुशे कामदुघे सर्वकामवरप्रदे सर्वभूतेषु मां प्रियं कुरु कुरु स्वाहा। आकर्षणी आवेशनी ज्वालामालिनी रमणी रामणी धरणी धारणनी तपनी तापिनी मदनी मादिनी शोषणी सम्मोहिनी नीलपताके महानीले महागौरी महाश्रिये महाचान्द्री महासौर्ये महामायूरे आदित्यरश्मि जाह्नवे यमघण्टे किणिकिणि चिन्तामणि सुगन्धे सुरभे सुरासुरोत्पन्ने सर्वकामदुघे यद्यथा मनीषितं कार्यं तन्मं सिद्ध्यतु स्वाहा। ॐ स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ स्वः स्वाहा ॐ महः स्वाहा ॐ जनः स्वाहा ॐ तपः स्वाहा ॐ सत्यं स्वाहा ॐ भूर्भुवः स्वः स्वाहा। यत एव वा गतं पापं तत्रैव प्रतिगच्छतु स्वाहेत्यों अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा। एषा महाबला नाम कथिता ते पराजिता नानया सदृशे रक्षा त्रिषु लोकेषु विद्यते। तमोगुणमयी साक्षात् रौद्री शक्तिरियं मता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः। मूलधारे न्यसेदेतां रात्रावेनां च संस्मरेत्। नीलजीमूतसङ्काशां तडित्कपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनस्यान्तः तादुकाहितपादकां दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललज्जिह्वां भृगुटे कुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः। सप्तधात्रीं शोषयन्तीं क्रूरदृष्ट्या विलोकनात्। त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः। पाशेन बद्ध्वा तं साध मानयन्तीं तदन्तिके। अर्धरात्रस्य समये देवीं ध्यायेन्महाबलां। यस्य अस्य वदेन्नाम जपेन्मन्त्रं निशान्तके। तस्य तस्य तथावस्थां कुरुते सापि योगिनी। ॐ बले महाबले असिद्धसाधनी स्वाहेत्या अमोघां पठति सिद्धां श्रीवैष्णवीं श्रीमत्पराजितविद्यां ध्यायेत्। दुःस्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धिः पठेद्विघ्नोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्द्वक्षरहीनमीडितं ततस्तु सम्पूर्णतमं प्रयान्तु मे। सङ्कल्पसिद्धिस्तु सदैव जायतां। तव तत्त्वं न जानामि कीदृशासि महेश्वरे। यादृशासि महादेवे तादृशायै नमो नमः। ॐ नीलोत्पलदलश्यामां भुजङ्गाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवी वैष्णवीमपराजितां बालेन्दुशेखरां देवीं वरदाभयदायिनीं नमस्कृत्य पपाठैनां मार्कण्डेयो महातपाः। मार्कण्डेय उवाच। शृणुष्व मुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधनीं देवीं वैष्णवीमपराजिताम्। ॐ नमो नारायणाय नमो भगवते वासुदेवाय नमोऽस्त्वनन्ताय सहस्रशीर्षाय क्षीरोदार्णवशायिने शेषभोगप्रियङ्काय गरुडवाहनाय अमोघाय अजाय अजिताय पीतवाससे। ॐ वासुदेव संकर्षण प्रद्युम्न अनिरुद्ध हयग्रीव मत्स्य कूर्म वाराह नृसिंह अच्युत वामन त्रिविक्रम श्रीधर राम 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 वरद वरद वरदो भव। नमोऽस्तु ते स्वाहा। ॐ असुर दैत्य यक्ष राक्षस भूत प्रेत पिशाच कूष्मांड सिद्ध योगिनी डाकिनी शाकिनी स्कंदग्रहान् उपग्रहान् नक्षत्रग्रहाश्चान्या हन हन पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चूर्णय चूर्णय शङ्खेन चक्रेण वज्रेण शूलेन गदया मुसलेन हलेन भस्मीकुरु कुरु स्वाहा। ॐ सहस्रबाहो सहस्रप्रहरणायुध जय जय विजय विजय अजित अमित अपराजित अप्रतिहत सहस्रनेत्र ज्वल ज्वल प्रज्वल प्रज्वल विश्वरूप बहुरूप मधुसूदन महावराह महापुरुष वैकुंठ नारायण पद्मनाभ गोविंद दामोदर हृषीकेश केशव सर्वासुरोत्सादन सर्वभूतवशंकर सर्वदुःस्वप्नप्रभेदन सर्वयन्त्रप्रभञ्जन सर्वनागविमर्दन सर्वदेव महेश्वर सर्वबन्धविमोक्षण सर्वाहितप्रमर्दन सर्वज्वरप्रणाशन सर्वग्रहनिवारण सर्वपापप्रशमन जनार्दन नमोऽस्तु ते स्वाहा। विष्णोर्यमनुप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धैर्विष्णोः परमवल्लभा नानया सदृशं किञ्चित् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता। पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि ह्यभयामपराजितां या शक्तिर्मामके वत्स रजोगुणमयी मता। सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता। सर्वकामदुधा वत्स शृणुष्वैतां ब्रवीमि ते। य इमामपराजितां परमवैष्णवीमप्रतिहतां पठति सिद्धां स्मरति सिद्धां महाविद्यां जपति पठति शृणोति स्मरति धारयति कीर्तयति वा न तस्याग्निवायुवज्रो पलाशनिवर्षभयं न समुद्रभयं न ग्रहभयं न चौरभयं न शत्रुभयं न शापभयं वा भवेत्। क्वचिद्रात्र्यन्धकारस्त्रिराजकुलविद्वेषे विषगरगरद वशीकरण विद्वेषणोच्चाटनवध बन्धनभयं वा न भवेत्। एतैर्मन्त्रैरुदाहृतैः सिद्धैः संसिद्धपूजितैः। ॐ नमोऽस्तु ते अभये अनघे अजिते अमिते अमृते अपरे अपराजिते पठति सिद्धे जपति सिद्धे स्मरति सिद्धे एकोनाशीति तमे एकाकिनी निश्चेतसे सुद्रुमे सुगंधे एकान्नशे उमे ध्रुवे अरुंधते गायत्री सावित्री जातवेदसे मानस्तोके सरस्वते धरणी धारणी सौदामनी अदिति दिति विनते गौरी गांधारी मातंगी कृष्णे यशोदे सत्यवादिनी ब्रह्मवादिनी काली कपालिनी करालनेत्र भद्रे निद्रे सत्योपयाचनकरे स्थलगतं जलगतं अंतरिक्षगतं वामां रक्ष सर्वोपद्रवेभ्यः स्वाहा। यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकबन्ध्या च या भवेत्। धारयेद्या इमां विद्या मेतैर्दोषैर्न लिप्यते। गर्भिणी जीववत्सा स्यात् पुत्रिणी स्यान्न संशयः। भूर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दनैः एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत्। रणे राजकुले द्यूते नित्यं तस्य जयो भवेत्। शस्त्रं वारयते ह्योषा समरे काण्डदारुणे गुल्मशूलाक्षिरोगाणां क्षिप्रं नाश्यति च व्यथां। शिरोरोगज्वराणां न नाशिनी सर्वदेहिनाम्। इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिमात्रेण भयं क्वापि न जायते। नोपसर्गा न रोगाश्च न योधा नापि तस्कराः। न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः। यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः। अग्नेर्भयं न वाताच्च न समुद्रान्न वै विषात्। कार्मणं वा शत्रुकृतं वशीकरणमेव च। उच्चाटनं विस्तम्भनं च विद्वेषणमथापि वा। न किञ्चित् प्रभवेत् तत्र यत्रैषा वर्तते भया। पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान्। हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्याम्बरधरां पद्मरागसप्रभां पाशाङ्कुशाभयवरैरलङ्कृतसुविग्रहां साधकेभ्यः प्रयच्छनतीं मन्त्रवर्णामृतान्यपि। नातः परतरं किञ्चिद् वशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा। प्रातः कुमारिकाः पूज्याः खाद्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रीत्या प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं दारिद्र्यदुःखशमनीं दौर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वरक्षसां डाकिनी शाकिनी स्कन्ध कूष्माण्डानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपतेः तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकहन्निकं द्वयह्निकं च चातुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं तथा चातुर्मासिकं पाञ्चमासिकं षाड्मासिकं वातिकपैतिकज्वरं श्लैष्मिकं सान्निपातिकं तथैव सततज्वरं मौहूर्तिकं पैत्तिकं शीतज्वरं विषमज्वरं द्वयह्निकं त्र्यह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयते नित्यं स्मरणादपराजिता। ॐ ह्रीं हन हन काली शर शर गौरी धम धम विद्ये आले ताले माले गंधे बंधे पच पच विद्ये नाशय नाशय पापं हर हर संहारय वा दुःस्वप्न विनाशिनी कमलस्थिते विनायकमातः रजनी संध्ये दुन्दुभिनादे मानसवेगे शङ्खिनी चक्रणी गदिनी वज्रिणी शूलिनी अपसमृत्युविनाशिनी विश्वेश्वरे द्रवणी द्राविणी द्रविणी द्राविणी केशवदयिते पशुपतिसहिते दुन्दुभिदमनि दुर्मद्दमनि शबरिकिरातिमातङ्गे ॐ द्रं द्रं ज्रं ज्रं क्रं क्रं तुरुत्तुरु ॐ द्रं कुरुक्कुरु ये मां द्विषन्ति प्रत्यक्षं परोक्षं परोक्षं वा तान् सर्वान् दमदम मर्दय मर्दय तापय तापय गोपय पातय पातय शोषय शोषय उत्साद उत्साद वा ब्रह्माणि वैष्णवी माहेश्वरी कौमारी वाराही नारसिंहे ऐन्द्रि चामुण्डे महालक्ष्मी वैनायिके औपेन्द्रि आग्नेयी चण्डी नैर्ऋते वायव्ये सौम्ये ऐशानी ऊर्ध्वमधो रक्ष प्रचण्डविद्ये इन्द्रोपेन्द्र भगिनी ॐ नमो देवी जये विजये शान्ति स्वस्ति तुष्टि पुष्टि विवर्धिनी कामाङ्कुशे कामदुघे सर्वकामवरप्रदे सर्वभूतेषु मां प्रियं कुरु कुरु स्वाहा। आकर्षणी आवेशनी ज्वालामालिनी रमणी रामणी धरणी धारणनी तपनी तापिनी मदनी मादिनी शोषणी सम्मोहिनी नीलपताके महानीले महागौरी महाश्रिये महाचान्द्री महासौर्ये महामायूरे आदित्यरश्मि जाह्नवे यमघण्टे किणिकिणि चिन्तामणि सुगन्धे सुरभे सुरासुरोत्पन्ने सर्वकामदुघे यद्यथा मनीषितं कार्यं तन्मं सिद्ध्यतु स्वाहा। ॐ स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ स्वः स्वाहा ॐ महः स्वाहा ॐ जनः स्वाहा ॐ तपः स्वाहा ॐ सत्यं स्वाहा ॐ भूर्भुवः स्वः स्वाहा। यत एव वा गतं पापं तत्रैव प्रतिगच्छतु स्वाहेत्यों अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा। एषा महाबला नाम कथिता ते पराजिता नानया सदृशे रक्षा त्रिषु लोकेषु विद्यते। तमोगुणमयी साक्षात् रौद्री शक्तिरियं मता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः। मूलधारे न्यसेदेतां रात्रावेनां च संस्मरेत्। नीलजीमूतसङ्काशां तडित्कपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनस्यान्तः तादुकाहितपादकां दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललज्जिह्वां भृगुटे कुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधात्रीं शोषयन्तीं क्रूरदृष्ट्या विलोकनात् त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः पाशेन बद्ध्वा तं साध मानयन्तीं तदन्तिके। अर्धरात्रस्य समये देवीं ध्यायेन्महाबलां यस्य अस्य वदेन्नाम जपेन्मन्त्रं निशान्तके तस्य तस्य तथावस्थां कुरुते सापि योगिनी। ॐ बले महाबले असिद्धसाधनी स्वाहेत्या अमोघां पठति सिद्धां श्रीवैष्णवीं श्रीमत्पराजितविद्यां ध्यायेत्। दुःस्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धिः पठेद्विघ्नोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्द्वक्षरहीनमीडितं ततस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायतां। तव तत्त्वं न जानामि कीदृशासि महेश्वरे यादृशासि महादेवे तादृशायै नमो नमः। ॐ नीलोत्पलदलश्यामां भुजङ्गाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवी वैष्णवीमपराजितां बालेन्दुशेखरां देवीं वरदाभयदायिनीं नमस्कृत्य पपाठैनां मार्कण्डेयो महातपाः। मार्कण्डेय उवाच शृणुष्व मुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधनीं देवीं वैष्णवीमपराजिताम्। ॐ नमो नारायणाय नमो भगवते वासुदेवाय नमोऽस्त्वनन्ताय सहस्रशीर्षाय क्षीरोदार्णवशायिने शेषभोगप्रियङ्काय गरुडवाहनाय अमोघाय अजाय अजिताय पीतवाससे। ॐ वासुदेव संकर्षण प्रद्युम्न अनिरुद्ध हयग्रीव मत्स्य कूर्म वाराह नृसिंह अच्युत वामन त्रिविक्रम श्रीधर राम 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 वरद वरद वरदो भव। नमोऽस्तु ते स्वाहा। ॐ असुर दैत्य यक्ष राक्षस भूत प्रेत पिशाच कूष्मांड सिद्ध योगिनी डाकिनी शाकिनी स्कंदग्रहान् उपग्रहान् नक्षत्रग्रहाश्चान्या हन हन पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चूर्णय चूर्णय शङ्खेन चक्रेण वज्रेण शूलेन गदया मुसलेन हलेन भस्मीकुरु कुरु स्वाहा। ॐ सहस्रबाहो सहस्रप्रहरणायुध जय जय विजय विजय अजित अमित अपराजित अप्रतिहत सहस्रनेत्र ज्वल ज्वल प्रज्वल प्रज्वल विश्वरूप बहुरूप मधुसूदन महावराह महापुरुष वैकुंठ नारायण पद्मनाभ गोविंद दामोदर ऋषिकेश केशव सर्वासुरोत्सादन सर्वभूतव शंकर सर्वदुःस्वप्न प्रभेदन सर्वयंत्र प्रभंजन सर्वनाग विमर्दन सर्वदेव महेश्वर। सर्वबन्धविमोक्षण, सर्वाहितप्रमर्दन, सर्वज्वरप्रणाशन, सर्वग्रहनिवारण, सर्वपापप्रशमन, जनार्दन नमोऽस्तु ते स्वाहा। विष्णौर्यमनुप्रोक्ता सर्वकामफलप्रदा, सर्वसौभाग्यजननी, सर्वभीतिविनाशिनी, सर्वैश्च पठितां सिद्धैर्विष्णोः परमवल्लभा। नानया सदृशं किञ्चित् दुष्टानां नाशनं परं, विद्यारहस्या कथिता वैष्णव्येषा पराजिता, पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि ह्यभयामपराजितां, या शक्तिर्मामके वत्स रजोगुणमयी मता, सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता न्यस्ता कर्मणि योजिता, सर्वकामदुधा वत्स शृणुष्वैतां ब्रवीमि ते। य इमामपराजितां परमवैष्णवीमप्रतिहतां पठति सिद्धां स्मरति सिद्धां महाविद्यां जपति पठति शृणोति स्मरति धारयति कीर्तयति वा न तस्याग्निवायुवज्रो पलाशनिवर्षभयं न समुद्रभयं न ग्रहभयं न चौरभयं न शत्रुभयं न शापभयं वा भवेत्। क्वचिद्रात्र्यन्धकारस्त्रिराजकुलविद्वेषे विषगरगरद वशीकरण विद्वेषणोच्चाटनवध बन्धनभयं वा न भवेत्। एतैर्मन्त्रैरुदाहृतैः सिद्धैः संसिद्धपूजितैः। ॐ नमोऽस्तु ते अभये अनघे अजिते अमिते अमृते अपरे अपराजिते पठति सिद्धे जपति सिद्धे स्मरति सिद्धे एकोनाशीति तमे एकाकिनी निश्चेतसे सुद्रुमे सुगन्धे एकान्नशे उमे ध्रुवे अरुन्धते गायत्रे सावित्रे जातवेदसे मानस्तोके सरस्वते धरणी धारणी सौदामनी अदिति दिति विनते गौरी गांधारे मातंगे कृष्णे यशोदे सत्यवादिनी ब्रह्मवादिनी काली कपालिनी करालनेत्र भद्रे निद्रे सत्योपयाचन करे स्थलगतं जलगतं अंतरिक्षगतं वामां रक्ष सर्वोपद्रवेभ्यः स्वाहा। यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकबन्ध्या च या भवेत्। धारयेद्या इमां विद्या मेतैर्दोषैर्न लिप्यते। गर्भिणी जीववत्सा स्यात् पुत्रिणी स्यान्न संशयः। भूर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दनैः एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत्। रणे राजकुले द्यूते नित्यं तस्य जयो भवेत्। शस्त्रं वारयते ह्योषा समरे काण्डदारुणे। गुल्मशूलाक्षिरोगाणां क्षिप्रं नाश्यति च व्यथां। शिरोरोगज्वराणां न नाशिनी सर्वदेहिनाम्। इत्येषा कथिता विद्या अभयाख्या पराजिता। एतस्याः स्मृतिमात्रेण भयं क्वापि न जायते। नोपसर्गा न रोगाश्च न योधा नापि तस्कराः। न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः। यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः। अग्निर्भयं न वाताच्च न समुद्रान्न वै विषात्। कार्मणं वा शत्रुकृतं वशीकरणमेव च। उच्चाटनं विस्तम्भनं च विद्वेषणमथापि वा। न किञ्चित् प्रभवेत् तत्र यत्रैषा वर्तते भया। पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान्। हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्याम्बरधरां पद्मरागसप्रभां पाशाङ्कुशाभयवरैरलङ्कृतसुविग्रहां साधकेभ्यः प्रयच्छनतीं मन्त्रवर्णामृतान्यपि। नातः परतरं किञ्चिद् वशीकरणमनुत्तमं रक्षणं पावनं चापि नात्र कार्या विचारणा। प्रातः कुमारिकाः पूज्याः खाद्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रीत्या प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं दारिद्र्यदुःखशमनीं दौर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वरक्षसां डाकिनी शाकिनी स्कन्ध कूष्माण्डानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपतेः तामहं ते प्रवक्ष्यामि सावधानमनः शृणु। एकहन्निकं द्वयह्निकं च चातुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं तथा चातुर्मासिकं पाञ्चमासिकं षाड्मासिकं वातिकपैतिकज्वरं श्लैष्मिकं सान्निपातिकं तथैव सततज्वरं मौहूर्तिकं पैत्तिकं शीतज्वरं विषमज्वरं द्वयह्निकं त्र्यह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयते नित्यं स्मरणादपराजिता। ॐ ह्रीं हन हन काली शर शर गौरी धम धम विद्ये आले ताले माले गंधे बंधे पच पच विद्ये नाशय नाशय पापं हर हर संहारय वा दुःस्वप्न विनाशिनी कमलस्थिते विनायकमातः रजनी संध्ये दुन्दुभिनादे मानसवेगे शङ्खिनी चक्रणी गदिनी वज्रिणी शूलिनी अपसमृत्युविनाशिनी विश्वेश्वरे द्रवणी द्राविणी द्रविणी द्राविणी केशवदयिते पशुपतिसहिते दुन्दुभिदमनि दुर्मद्दमनि शबरिकिराति मातङ्गे। ॐ द्रं द्रं ज्रं ज्रं क्रं क्रं तुरुत्तुरु ॐ द्रं कुरुक्कुरु ये मां द्विषन्ति प्रत्यक्षं परोक्षं परोक्षं वा तान् सर्वान् दम दम मर्दय मर्दय तापय तापय गोपय पातय पातय शोषय शोषय उत्साद उत्सादव ब्रह्माणि वैष्णवी माहेश्वरी कौमारी वाराही नारसिंहे ऐन्द्रि चामुण्डे महालक्ष्मी वैनायिके औपेन्द्रि आग्नेयी चण्डी नैर्ऋते वायव्ये सौम्ये ऐशानी ऊर्ध्वमधोरक्ष प्रचण्डविद्ये इन्द्रोपेन्द्र भगिनी। ॐ नमो देवी जये विजये शान्ति स्वस्ति तुष्टि पुष्टि विवर्धिनी कामाङ्कुशे कामदुघे सर्वकामवरप्रदे सर्वभूतेषु मां प्रियं कुरु कुरु स्वाहा। आकर्षणी आवेशनी ज्वालामालिनी रमणी रामणी धरणी धारणनी तपनी तापिनी मदनी मादिनी शोषणी सम्मोहिनी नीलपताके महानीले महागौरी महाश्रिये महाचान्द्री महासौर्ये महामायूरे आदित्यरश्मि जाह्नवे यमघण्टे किणिकिणि चिन्तामणि सुगन्धे सुरभे सुरासुरोत्पन्ने सर्वकामदुघे यद्यथा मनीषितं कार्यं तन्मं सिद्ध्यतु स्वाहा। ॐ स्वाहा ॐ भूः स्वाहा ॐ भुवः स्वाहा ॐ स्वः स्वाहा ॐ महः स्वाहा ॐ जनः स्वाहा ॐ तपः स्वाहा ॐ सत्यं स्वाहा। ॐ भूर्भुवः स्वः स्वाहा। यत एव वा गतं पापं तत्रैव प्रतिगच्छतु स्वाहेत्यों। अमोघैषा महाविद्या वैष्णवी चापराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा। एषा महाबला नाम कथिता ते पराजिता नानया सदृशे रक्षा त्रिषु लोकेषु विद्यते। तमोगुणमयी साक्षात् रौद्री शक्तिरियं मता कृतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः। मूलधारे न्यसेदेतां रात्रावेनां च संस्मरेत्। नीलजीमूतसङ्काशां तडित्कपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलं शङ्खं च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनस्यान्तः तादुकाहितपादकां दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललज्जिह्वां भृगुटे कुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधात्रीं शोषयन्तीं क्रूरदृष्ट्या विलोकनात् त्रिशूलेन च तज्जिह्वां कीलयनतीं मुहुर्मुहुः पाशेन बद्ध्वा तं साध मानयन्तीं तदन्तिके। अर्धरात्रस्य समये देवीं ध्यायेन्महाबलां यस्य अस्य वदेन्नाम जपेन्मन्त्रं निशान्तके तस्य तस्य तथावस्थां कुरुते सापि योगिनी। ॐ बले महाबले असिद्धसाधनी स्वाहेत्या अमोघां पठति सिद्धां श्रीवैष्णवीं श्रीमत्पराजितविद्यां ध्यायेत्। दुःस्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धिः पठेद्विघ्नोपशान्तये। यदत्र पाठे जगदम्बिके मया विसर्गबिन्द्वक्षरहीनमीडितं ततस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु सदैव जायतां। तव तत्त्वं न जानामि कीदृशासि महेश्वरे यादृशासि महादेवे तादृशायै नमो नमः। श्री अपराजिता स्तोत्रं श्री जगदम्बार्पणमस्तु।